देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्डनायक वेदनारायणस्वामिन् रामवेदप्रिया रामवेदसेवाम् अवधारय। ॐ देवरुभ्यो नमः। हरिः ॐ मेधातिथिः कामः वित्तर्गायत्री विष्णु चक्रामानि राधानि राधानि देवदेवोत्तमः देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्डनायक वेदनारायणस्वामिन् अथर्ववेदप्रिया अथर्ववेदसेवाम् अवधारय। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ ओमित्यग्रे व्याहरेत् नम इति पश्चात् नारायणायेत्युपरिष्टात् ओमित्येकाक्षरं नम इति द्वे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्याष्टाक्षरं पदम् यो ह वै नारायणस्याष्टाक्षरं पदमध्येति अनपब्रवः सर्वमायुरेति विन्दते प्राजापत्यगं राजस्पोषं गौपत्यम् ततोऽमृतत्वमश्नुते ततोऽमृतत्वमश्नुत इति य एवं वेद। हरिः ॐ। स्वस्ति। देवदेवोत्तमा देवता सार्वभौम अखिलाण्डकोटि ब्रह्माण्डनायक वेदनारायणस्वामिन् तच्छास्त्रप्रिया शस्त्रास्त्रदेवाम् अवधारय।